ॐ पावकानः सरस्वती वाजेभिर्वा जिनेवती यज्ञं वष्टुधिया वसुः यज्ञं वष्टुधिया वसुः। नमः सरस्वत्यै। अहमस्मि डॉक्टर विपिन कुमारः। बाल्यकालादेव संस्कृत वाङ्मये मम रुचिः अस्ति, यतोहि मम प्राथमिक शिक्षा गुरुकुले अभवत्। तदनन्तरं राष्ट्रीय संस्कृत संस्थानस्य मुम्बै परिसरात् शास्त्रीं शिक्षाशास्त्रीम् आचार्यं च कृतवान्। शास्त्री कक्षायाम् अखिल भारतीय शास्त्रीय स्पर्धासु अष्टाध्यायी सूत्र कंठपाठ स्पर्धायां तृतीय स्थानं प्राप्तम्। तानि च सूत्राणि 4,000 सूत्राणि अद्यापि कंठस्थितानि सन्ति। एषां पारायणं यथा अवसरं करोमि। शिक्षाशास्त्री कक्षायां च स्वर्णपदकं प्राप्तम्। ततः परं श्री सोमनाथ संस्कृत विश्वविद्यालयतः विद्यावारिधि कृता इति मम परिचयः। यां परम्पराम् अधिकृत्य मया शिक्षा गृहीता, सा परम्परा भारतीय ज्ञान परम्परासु महत्वपूर्ण स्थानं बिभर्ति। यावत् भारते प्रतिजनपदं ग्रामे वा गुरुकुलानि आसन्, तावत् देशोऽयं विश्वगुरोः पदम् अलञ्चकार। सर्वत्र गुरुकुलेषु साङ्गोपाङ्गं शास्त्राणाम् अध्ययन अध्यापनं भवति स्म। सर्वे जनाः सामाजिकाः, सर्वे ब्राह्मणाः, क्षत्रियाः, वैश्याः, शूद्राश्च स्वकर्तव्यानां स्वोत्तरदायित्वानां च निर्वहनं श्रद्धया निष्ठया च कुर्वन्ति स्म। अतः राजा अश्वघोषेण उद्घोषणा कृता, नमेस्तेनो जनपदेन कदर्यो न मद्यपः नानाहिताग्निर्न विद्वान् न स्वैरी स्वैरिणी कुतः। गुरुकुलेषु, पाठशालासु, विश्वविद्यालयेषु च सर्वत्र द्वे विद्ये वेदितव्ये इति परम्परा आसीत्। तत्र परा अपरा इत्यनयोः द्वयोरपि अध्ययन अध्यापनं सर्वत्र भवति स्म। पराविद्यायाम् 18 विद्याः परिगणिताः सन्ति। यथोच्यते विष्णुपुराणे अङ्गानि वेदाश्चत्वारो मीमांसा न्याय विस्तरः धर्मशास्त्रं पुराणं च विद्याहेता 14 आयुर्वेदो धनुर्वेदो गान्धर्वश्चेति ते त्रयः अर्थशास्त्रं चतुर्थं च हि 18 ताः। अपराविद्यायां पृथिवी तृणम् आरभ्य प्रकृति पर्यन्तानां पदार्थानां बोधः भवति। तत्र रसायन विज्ञानं, जीव विज्ञानं, वनस्पति विज्ञानं, सामाजिक विज्ञानं, कृषि विज्ञानं, कामशास्त्रं, अर्थशास्त्रं, गणितं, भूगोलं, खगोलं चेत्यादयः नाना विषयाः अन्तर्भूताः भवन्ति। एतेषां भारतीय परम्परायाः शास्त्राणाम् अध्ययन अध्यापनं सर्वप्रथमम् उच्चारणं, ततः परं सूत्रकण्ठस्थीकरणं, शब्दरूपाणां धातुरूपाणां च स्मरणम्, अतः परं काशिका, महाभाष्यं, निघण्टुः, निरुक्तं, ततः परं छन्दशास्त्रं, मनुस्मृतिः, रामायणं, महाभारतं, विदुरनीतिः, अतः परं दर्शनं, उपनिषद, ब्राह्मण, आरण्यकादि ग्रन्थानाम् अध्ययनं, ततः परम् आयुर्वेदः, चरक, सुश्रुतादि ग्रन्थानाम् अध्ययनं, ततः परं ज्योतिषं, गणितम् इत्यादयः विषयाः अन्तर्भूताः आसन्। भारतीय ज्ञान परम्परायाम् एका परम्परा नासीत्, अनेकाः आसन्, अनेकानि च शास्त्राणि आसन्। अस्मिन् प्रसङ्गे सुकविः, प्रसिद्धः नाट्यकारः, साहित्यशास्त्रकारः श्री राजशेखरः वदति, सरितामिव प्रवाहाः तुच्छाः प्रथमं यथोत्तरं विपुलाः ये शास्त्र समारम्भा भवन्ति लोकस्य ते वन्द्याः। अत्र लोकस्य इति पदं विहाय अन्यानि सर्वाण्यपि पदानि बहुवचने प्रयुक्तानि सन्ति। प्रवाहाः, तुच्छाः, विपुलाः, वन्द्याः। अनेन ज्ञायते यत् पुरा भारतीय ज्ञान परम्परायां ज्ञानस्य अनेकाः नद्यः आसन्। ताः सर्वाः प्रारम्भकाले उद्गमकाले च सूक्ष्मरूपात्मिकाः तुच्छाः आसन्, उत्तरं विपुलाः अभवन्। तासु परम्परासु सूत्र परम्परा, व्याख्या परम्परा, संवाद परम्परा, कथा परम्परा, शंका समाधान परम्परा, निर्वचन परम्परा च मुख्याः आसन्।
तत्रादौ प्रथमा परंपरा विद्यते सूत्रपरंपरा। अत्र व्याकरणस्य सूत्राणि अंतर्भूतानि भवन्ति। न केवलं व्याकरणस्य अपितु न्यायसूत्रं, सांख्यसूत्रं, वैशेषिकसूत्रं, मीमांसासूत्रं, योगसूत्रं, नास्तिकदर्शनानां, जैनबौद्धादि ग्रन्थानाम् अपि सूत्राणि सन्ति। द्वितीया परंपरा विद्यते व्याख्या परंपरा। ऋषयः मुनयः आचार्याः च पदच्छेदः पदार्थोक्ति विग्रह वाक्य योजना आक्षेपवत् समाधानं व्याख्यानं षड्विधं मतम् इति क्रमेण विषयाणां प्रतिपादनं विवेचनं च कुर्वन्ति स्म। तृतीया परंपरा विद्यते संवाद परंपरा। अस्याः परंपरायाः प्राधान्य उपनिषत्सु दृश्यते। दुरूह विषयाणाम् अवबोधनाय एतस्याः परंपरायाः अनुकरणं ऋषिभिः कृतं। तत्र यम नचिकेता संवादः, आरुणि श्वेतकेतु संवादः, याज्ञवल्क्य जनक संवादः, याज्ञवल्क्य मैत्रेयी संवादः, नारद सनत कुमार संवादः, अन्यच्च वेदे यम यमी संवादः, पुरुरवा उर्वशी संवादः, लौकिक साहित्ये यक्ष युधिष्ठिर संवादः, एते संवादाः अस्याः परंपरायाः संपोषकाः वर्तन्ते। अपरा परंपरा विद्यते कथा परंपरा। छान्दोग्य उपनिषदि इंद्र विरोचन कथा, केनोपनिषदि यक्षोपाख्यानं, कठोपनिषदि च नचिकेतोपाख्यानम्, अन्यानि अपि उपाख्यानानि पुराणेषु दरीदृश्यन्ते। अन्यच्च पंचतंत्रं, हितोपदेशः, कथा सरित्सागरादयः ग्रन्थाः अस्यामेव परंपरायां समाविष्टाः सन्ति। अन्या एका परंपरा विद्यते शंका समाधान परंपरा। आहोस्वित् प्रश्न विचिकित्सा इत्यपि वक्तुं शक्यते। सृष्टि विज्ञानस्य विषये पिपलाद ऋषिणा षड् ऋषीणां शंकायाः समाधानं प्रदत्तम्। अपि च महाभाष्ये पदे पदे एतस्याः परंपरायाः दर्शनं भवति। अपरा एका परंपरा विद्यते निर्वचन परंपरा। निर्वचन परंपरा इयं वेदार्थ ज्ञान परंपरायां प्राचीनतमा विद्यते। इयं ब्राह्मण ग्रंथेषु, आरण्यकेषु, उपनिषत्स्वपि वरीवर्ति। साम्प्रतं निरुक्तं विहाय अन्यः कोऽपि अस्याः परंपरायाः निर्वाहनाय समुपलब्धो नास्ति। साम्प्रतम् अयमेव ग्रन्थः सर्वलोकप्रियः, सर्वातिशायी च विद्यते। भारतीय ज्ञान परंपरायां व्याकरणमपि विद्यते। सर्वशास्त्रोपकारकत्वं जीवातु भूतं मुखमिव विद्योतति व्याकरणं। व्याकरणस्य आद्य प्रवर्तकः ब्रह्मा आसीत्। व्याकरणस्य परंपरा संस्कृत शास्त्रस्य इतिहासे एवं श्रूयते। ब्रह्मा बृहस्पते, बृहस्पति इंद्राय, इंद्रो भरद्वाजाय, भरद्वाजः ऋषिभ्यो, ऋषयो ब्राह्मणेभ्यो व्याकरणम् उपदिदेश। अस्य व्याकरणस्य संप्रदाय द्वयं प्रसिद्धं। तत्र प्रथमः संप्रदायः ऐन्द्र संप्रदायः, द्वितीयः संप्रदायः माहेश्वर संप्रदायः। ऐन्द्र संप्रदायस्य व्याकरणं कातंत्र व्याकरणं, माहेश्वर संप्रदायस्य च व्याकरणं पाणिनीय व्याकरणं। वैयाकरण निकाये पंचांगम व्याकरणम् इति दृश्यते, तच्च पाणिनीयमेव। तद्यथा सूत्रपाठः, धातुपाठः, गणपाठः, उणादिकोशः, लिंगानुशासनम्। अस्य व्याकरणस्य त्रिविध विकासः अस्मिन् जगति दृश्यते। तत्र प्रथमः अष्टाध्यायी क्रमः, द्वितीयः प्रक्रिया क्रमः, तृतीयश्च दार्शनिक क्रमः। तिसृषु धारासु अष्टाध्यायी क्रमः प्रक्रिया क्रम दार्शनिक क्रमयोः महत्त्वं बिभर्ति। सेयम् अष्टाध्यायी अष्टभिः अध्यायैः चतुस्सहस्र सूत्रैश्चापि समलंकृता वर्तते। अस्मिन् प्रवाहे अष्टाध्यायी प्रथमावृत्ति, वामन जयादित्य कृत कृति काशिका, पातंजल महाभाष्यं, भट्टोजी दीक्षितस्य च शब्दकौस्तुभ इत्यादयः ग्रन्थाः मुख्याः सन्ति। द्वितीयः क्रमः वर्तते प्रक्रियाक्रमः। प्रक्रियाक्रमानुसारिणी विकासे धर्मकीर्तेः रूपावतारः रामचन्द्राचार्यस्य च प्रक्रियाकौमुदी, भट्टोजी दीक्षितस्य सिद्धान्तकौमुदी, प्रौढमनोरमा, श्रीमद् नागेश भट्टस्य च लघुशब्देन्दुशेखर इत्यादयः ग्रन्थाः मुख्याः सन्ति। तृतीयः क्रमः वर्तते दार्शनिक क्रमः। अस्मिन् क्रमे वैयाकरणेषु स्फोटायन ऋषिः स्मर्यते। अयमेव सम्भवतः स्फोटवादस्य प्रवर्तकः स्यात्। शब्दतत्त्वस्य अति प्राचीन चिन्तकेषु
औदुम्बरायणाचार्यः संग्रहकारो व्याडिश्चापि सम्मन्यते। तदनु पातञ्जल महाभाष्यम् आचार्य भर्तृहरेर् वाक्यपदीयं कौण्डभट्टस्य वैयाकरण भूषणसारः नागेशस्य च मंजूषात्रयी वैयाकरणानां दार्शनिक चिन्तनानां प्रतिपादक ग्रंथ शिरोमणयो विलसन्ति। अन्यः एकः अपि क्रमः श्रूयते प्रतिपदोक्त क्रमः महाभाष्यस्य पस्पसान्निके शब्दोपदेशकाले पतञ्जलि आह किं शब्दानां प्रतिपत्तौ प्रतिपदपाठः कर्तव्यः नेत्याह अनभ्युपाय एष शब्दानां प्रतिपत्तौ प्रतिपदपाठः एवं हि श्रूयते। बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं शब्द प्रतिपदोक्तानां शब्दपारायणं प्रोवाच नान्तं जगाम बृहस्पतिश्च प्रवक्ता इन्द्रश्च अध्येता अयं क्रमः प्रतिपदोक्त क्रमः एवं आसीत् भारतीय ज्ञान परंपरा। तदनु सर्वशास्त्रोपकारकत्वं प्रधाने च कृतो यत्नः फलवान् भवतीति व्याकरणस्य अध्ययन अध्यापन परंपरा। एतेषां शास्त्राणां परंपरया अध्ययनेन परिशीलनेन च अयं देशः पुनः विश्वगुरोः पदम् अलङ्करिष्यति। तदा भाररतं भारतं न भादीप्तौ प्रकाशरतं भारतं भविष्यति इति उक्त्वा विरमामि। जयतु भारतीय ज्ञान परंपरा, जयतु व्याकरण शास्त्र परंपरा, जयतु च भारतं। धन्यवादाः।